वन्दे सत्यप्रियगुरुं वन्दारुसुरसत्तरुम्। वृन्दावने समासीनं मन्दस्मितशुभाननम्। श्रीसत्यपूर्णसम्भूतं व्यासदूतं बहुश्रुतम्। दासचातकजीमूतं भूसुरेन्द्रमिह स्थितम्। श्रीसत्यविजयाम्भोधिजातं श्रीशकरं भजे। कीशवीराख्यमधुरावासं श्रीशपदार्चकम्। भूतले ख्यातचारित्र्यं सेतुयात्राफलप्रदम्। वातपोताभिमुख्येन स्फीतकूर्मासने स्थितम्। वैघायसि मिलद्रम्यकृतमालासरित्तटे। मठे स्थितं महाश्चर्यचर्यं सन्तं सदाश्रये। सत्यबोधसमाराध्यं मत्तमायि प्रमाथिनम्। चित्तशुद्धिप्रदं नृणां यत्यधीशमहं भजे। विप्रपुत्रं परेतं यः क्षिप्रं प्रादात्स्वतेजसा। अग्रहीद्रामभद्रं यो विग्रहाच्छुभविग्रहम्।